व्यास उवाच ब्रह्मलोकादूर्ध्वभागे सर्वलोकोऽस्ति यः श्रुतः मणिद्वीपः स एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकोस्ततः स्मृतः पुरा पराम्बयैवायं कल्पितो मनसेच्छया सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वास्मात् सर्वलोकोऽधिकः स्मृतः नैतत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित् छत्रीभूतं त्रिजगतो भवसन्तापनाशकम् छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सप्तम बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्सङ्गस्तनोत्कीर्णतरङ्गशतसङ्कुलः रत्नाच्चवालुकायुक्तो जशशङ्खसमाकुलः वीचिसङ्घर्षसञ्जातलहरीकरणशीतलः नानाध्वजसमायुक्ता नानापोतगतगतैः विराजमानः परितस्तीररत्नद्रुमो महान् तदुत्तरमयो धातु निर्मितो गगने ततः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरण नानायुद्धविशारदाः रक्षकानि वसन्त्यत्र मोदमानाः समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नुप दर्शनार्थं समायान्ति ये देवा जगदीशितुः तेषां गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः हयहेषाखुराघातभगिरीकृतधिम्मुखः गणैः किल किलारावैर्वेतहस्तैश्च ताडिताः सेवका देवसङ्घानां भ्राजन्ते तत्र भूमिपा तस्मिन् कोलाहले राजन्न शब्दः केनचित् क्वचित् कस्यचिच्छ्रूयतेऽत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरं महासारधातुनिर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि यच्चिरः तेजसास्याच्च तरुणः पूर्वसालादयं परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातीयः सन्ति सर्वास्तास्तत्र सन्ति च निरन्तरं पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः पनसावकुलालोद्रा कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गा कट्पलास्तथा पाटलामुचुकुन्दाश्च फलिन्यो जगनेपलाः तालास्तमालासालाश्च कङ्कोला नागभद्रकाः पुन्नागापीलवः साल्वकावै कर्पूरशाकिनः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तदा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खज्जूरायूधिकास्तालपर्णैश्चैव तदेक्षवः क्षीरवृक्षाश्च कदिराश्चिञ्चाभल्लातकास्तथा रुचका कुटजा वृक्षा बिल्ववृक्षास्तदैव च तुलसीनां वनान्येवं मल्लिकानां तदैव च इत्यादितरुजातीनां वनान्युपवनानि च
नानावापीशतैर्युक्तान् एवं सन्ति धराधिपा कोकिलारावसंयुक्ता कुञ्जभ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धश्चायास्तपोत्तमाः नाना ऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतः सुखव्रातसारिका पक्षमारुतैः हंसपक्षः समुद्भूतव्रातव्रातैश्चलद्रुमम् सुगन्धग्राहि पवनपूरितम् तद्वनोत्तमम् सहितम् हरिणीयूदैर्धावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्य केकारावै सुखप्रदैः नादितम् तद्वनम् दिव्यम् मधुस्राविसमन्ततः कांस्यशालादुत्तरे तु ताम्रशालः प्रकीर्तितः चतुरस्रः समाकारमुन्नत्या सप्तयोजनः द्वयोस्तु शालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषाम् तरूणाम् पुष्पाणि काञ्चनाभानि भूमिप पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसरति समन्ततः तद्वनम् रक्षितम् राजन् वसन्तेन तु नानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघार्नितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने समस्तबककन्दुकैः अतीव रम्यम् विपिनम् मधुस्राविसमन्ततः दशयोजनपर्यन्तम् कुसुमामोदवायुना पूरितम् दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितम् तद्वनम् दिव्यम् मत्तकोकिलनादितम् वसन्तलक्ष्मी संयुक्तम् कामिकामप्रवर्धनम् ताम्रशालादुत्तरत्तशीसशालः प्रकीर्तितः समुच्चाय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये शालयोस्तु द्वयोर्नृप दशयोजनगन्धस्तु प्रसूनानाम् समन्ततः हिरण्याभानि कुसुमान्युत्पल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नामकस्तस्या वाटिकाया नृपोत्तमा शुक्रश्री च शुचिश्री च द्वे भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनाम् वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारः शोभितो राजन् शीतलाम्बुनिषेविभिः शीसशालादुत्तरत्राप्यारकूटमयः शुभः प्राकारो वर्तते राजन्मुनियोजनधैर्यवान् हरिचन्दनवृक्षाणाम् वाटी मध्ये तयोः स्मृता शालयोरधिनाथस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचः स्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभश्रीचन्नभस्य श्रीस्वरस्यारस्य मालिनी अम्बादुलानि रत्नैश्च भ्रामन्ते मेघयन्तिका वर्षयन्ति च पुनिका वारिधारा च सम्मताः वर्षस्थो द्वादश प्रोक्ता शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः
सरांसि कलुषाम्भूनि रागचित्तसमानि च वसन्ति देवासिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च ये देव्यर्थं समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठाता सम्प्रोक्ता शरदृतुरनामयः विशुलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गना सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वाण्ये देवी कर्मकारिणः तत्रादिनादः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगुणः सायुधः सर्वान् रागिणो रञ्जयन् नृपा सहस्री च सहस्य श्रीर्द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णः सालसम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधारा प्रवर्तन्ते सहस्रशः याभिर्निप्पीतपीताभिर्निजानन्दोऽनुभूयते तत्रादिनादः सम्प्रोक्तशैशिरर्तुर्महोदयः तपस्वी च तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्याम् वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्ना महानन्दसमन्विताः साङ्गना परिवार्यैस्तु सङ्गसः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालकुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालबालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिता द्रुमाः वनभूपक्षिणश्चैव रत्नवर्णजलानि च मण्डपा मण्डपस्तम्बा सरांसि कमलानि च प्राकारे तत्र यद्यस्यात् तत्सर्वम् तत्समम् भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात् परो नृप दिक्पालानि वसन्त्यत्र प्रतिब्रह्माण्डवर्तिनाम् दिक्पालानाम् समुष्ट्यात्मा रूपास्फूर्जज्वरायुधाः पूर्वाशायाम् समुत्तुङ्गशृङ्गापूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात् ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तप्रतापवान् देवसेना परिवृतो राजते तस्य सक्रतुः देवाङ्गना गणयुता सची तत्र विराजते वह्निकोणे वह्निपुरे वह्निपूसदृशी नृपा स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां याशायाम् यमपुरी तत्र दण्डधरो महान् स्ववठैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतोपास्वत्तनयोऽस्ति यमो महान् नैऋत्याम् दिशि राक्षस्याम् राक्षसै परिवारितः खड्गदारे स्फुरन्नास्ते निर्वृतिर्निजशक्तियुक् वारुण्याम् वरुणो राजा पाशधारी प्रतापवान् महायशसमारूढो वारुणी मधुविह्वलः
निजशक्ति समायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्रादितिष्ठति वायुसाधन संसिद्ध योगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहन संस्कृतः मरुद्गणैर्परिवृतो निजशक्ति समन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप यक्षादिराजस्तत्रास्ते वृद्धिरुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलोदननायकः मणिभद्रः पूर्णभद्रो मणिमान् मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनघ्यरत्नखचितो यत्र रुद्रोदिदैवतम् मन्युमाम् दीप्तनयनो बद्धपृष्ठमहेशुडिः स्फूर्जद्धनुर्वामहस्तो विद्यद्धन्वभिरावृतः स्वसमानैरसङ्ख्यात रुद्रैर्शूलवरायुधैः विकृतास्यैकराळास्यैर्वमद्वह्निभिरावृतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचराये च ये च भूमिचरा स्मृताः रुद्राद्या ये स्मृता रुद्रास्त्यै सर्वैश्च समावृतः रुद्राणी कोटिसहितो भद्रकाళ్यादिमातृभिः नानाशक्तिसमाविष्टधामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते मुण्डमालाधरो नागबलयो नागकन्धरः व्याघ्रचर्मपरीदानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमदादिगणावृतः निनदड्डमरुद्वानैर्बधिरीकृतदिन्मुखः अट्टहासास्फोटशब्दैः सन्त्रासितनवस्तलः भूतसङ्गसमाविष्टो भूताभासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च। व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनपान्दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाश्शतशो नृप मध्ये भुवि समासीनाश्चतुष्षष्टिमिताकलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासाम् तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिभार्यस्थिता सदा स्वस्वलोकजनैर्जुष्टा स्वस्ववाहनहेतिभिः तासाम् नामानि वक्ष्यामि शृणुत्वम् जय मे जय पिङ्गलाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिख्या माया संज्ञा वसुन्धरा त्रिलोकदात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला च मला तत्त्वदरुणी पुनरारुणी प्रकृतिर्विकृतिर्सृष्टिस्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यान्या सुरासुरविमर्दिनी लम्बोष्टी चार्वकेशी च बहुशीर्षा वृकोदरी प्रधरेखाह्वया पश्चाश्च शिरेखा तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपालास्या तत्पश्चान्मदनातुरा अनङ्गानङ्गमदना तथैवान्नङ्गमेखला अनङ्गकुसुमा पश्चाद्विश्वरूपासुरादिका क्षयङ्करी भवेश्चक्तिर्रक्षोभ्या च ततः परम् सत्यवादिन्यत प्रोक्ता बहुरूपा शुचिव्रता
उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः ज्वलज्जिह्वानना सर्वा वमन्त्यो वह्निमुल्बणम् जलम् पिबामः सकलम् संहरामो विभावसुम् पवनम् स्तम्भयामोऽद्य भक्षयामोऽखिलम् जगत् इति वाचम् सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधरा सर्वा युद्धायैर्वोत्सुका सदा दंष्ट्वा कटकटारावैर्बधिरीकृतदिन्मुखाः पिङ्गोर्ध्वकेस्य सम्प्रोक्ताश्चापबाणकरा सदा शताक्षौहिणिका सेनाप्याकैकस्या प्रकीर्तिता एकैकसिक्तेः सामर्थ्यम् लक्षब्रह्माण्डनाशने शताक्षौहिणिका सेना तादृशीमुपसप्तमा किम् न कुर्याज्जगत्यस्मिन् न शक्यम् वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानाम् गणना नास्ति हयानाम् करिणाम् तथा शस्त्राणाम् गणना तद्वद्गणानाम् गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनधैर्येण प्राकारो वर्तते महान् बाष्पजपाप्रसूनावो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तत्त्वासि सदनानि च पक्षिणस्तम्भपर्याश्च वृक्षा वाप्यः सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहः तन्मध्यस्था महादेव्यो द्वात्रिंशच्चक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिभार्य समन्ततः गोमेदसाले सन्नद्धा पिशाचवदना नृपा स्वर्लोकवासिभिर्नित्यम् पूजिताश्चक्रबाहवः क्रोधरक्षे क्षणाभिन्धि पचच्चिन्दिदहेति च वदन्ति सततम् वाचम् युद्धोत्सुकहृदन्तराः एकैकस्या महाशक्तेर्दशाक्षौहिणिका मता सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशनी तादृशीनाम् महासेना वर्णनीया कथम् नृपा रथानाम् नैव गणानाम् वाहनानाम् तदैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते तासाम् नामानि वक्ष्यामि पापनाशकराणि च विद्या ह्रीपुष्टयः प्रज्ञासिनी वालीकुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणी रुद्धिधा शुभा कालरात्रिर्महारात्रिर्भद्रकाळीकपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डाशिखण्डिनी निशुम्भशुम्भमधिनी महिषासुरमर्दिनी इन्द्राणी चैव रुद्राणी शङ्करातशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी अम्बिकाह्लादिनी पश्चादित्येवं शक्तयः स्मृताः यद्येता कुपिता देव्यस्तदा ब्रह्माण्डनाशनम् पराजयो न चैतासाम् कदाचित् क्वचिदस्ति गोमेदकमयादग्रे सद्वज्रमणि निर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाभद्रो नववृक्षसमुज्ज्वलः सारस्तन्मध्यभूम्यादि सर्वम् हीरमयम् स्मृतम् गृहाणि वीथयोरत्या महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशा दीर्घिका श्रेणयो वाप्यस्तडागा कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालवृन्तकरा काश्चिच्चषकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चित्तच्छत्रधारिण्यश्चामराणाम् विदारिकाः नानावस्त्रधरा काश्चित् पुष्पकराम्बुजाः
नानादर्शकराः काश्चित् चाचित् कुङ्कुमलेपनम् धारयन्त्यः कज्जलम् च सिन्दूरचषकम् परा काचित् चित्रकनिर्मात्र्य पादसंवाहने रताः काचित् भूषाकारिण्यो नानाभूषाकरापराः पुष्पभूषणनिर्मात्य पुष्पशृङ्गारकारिकाः नानाविलासचतुरा बह्व्य एवं विधा पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपाले शवशात् तुच्छीकृतजगत्त्रयाः एतादूत्य स्मृता देव्य शृङ्गारमदगर्विताः तासाम् नामानि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात् तदा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्दामसमानाञ्जक्वणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशला सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तदैतासाम् प्राकाराद् बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैढूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैढूर्यभूमि सर्वापि गृहाणि विविधानि च वीथ्योरध्या महामार्गा सर्वे वैढूर्यनिर्मिताः वापि कूपतडागाश्च स्रवन्तीनाम् तटानि च वालुका चैव सर्वापि वैढूर्यमणिनिर्मिता तत्राष्टदिक्षु परितो ब्रह्म्यादीनाम् च मण्डलम् निजैर्गणैर्परिवृतम् राजते भुपसत्तमा प्रतिब्रह्माण्डमातॄणाम् ताः समष्टयैरिताः ब्राह्मी महेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तदेन्द्राणी चामुण्डा सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मा रुद्रादिदेवानाम् समाकारास्तु ता स्मृताः जगत्कल्याणकारिण्य स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वाशु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहा कोटिशस्सिविकास्तथा हंसा सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्युक्तास्यन्दनास्तद्वत् कोटिशो नृपनन्दना पार्ष्णिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैढूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसाविन्द्रनीलास्म निर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापि कूपतडागाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मम् तु सम्प्रोक्तम् बहुयोजनविस्तृतम् षोडशारम् दीप्यमानम् सुदर्शनमिवापरम् तत्र षोडश शक्तीनाम् स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्तिः तासाम् नामानि वक्ष्यामि शृणु मे नृपसत्तमा कराळी विकराळी च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मी श्रुतिश्चैव स्मृतिधृतिः श्रद्धा मेधामतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतसङ्काश करबालकराम्बुजाः समाकेटकधारिण्यो युद्धो प्राकान्तमानसाः सेनान्यः सकलायेता श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानाम् शक्तीनाम् नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः
एतत्पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ता प्राकारबुदिदो 10 योजनदैर्घ्यवान् मध्यभूपूर्ववक्त्रोक्ता तन्मध्येष्टदलाम्बुजम् मुक्ता मणिगणाकीर्णम् विस्तृतम् तु सकेसरम् तत्र देवी समाकारा देव्यायुधधरा सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशला सर्वकार्येषु स्वामि कार्यपरायणाः देव्यभिप्राय बोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ता प्रतिब्रह्माण्डवर्तिनाम् प्राणिनाम् ता समाचारम् ज्ञानशक्त्या विदन्ति च तासाम् नामानि वक्ष्यामि मत्तः शृणुकोत्तमा अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवरा भीतिधरा अरुणविग्रहः विश्वसम्बन्धिनीम् वार्ताम् बोधयन्ति प्रतिक्षणम् मुक्ता सालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो 10 योजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तदैव च षट्कोणमत्र विस्तीर्णम् कोणस्तादेवता शृणुः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगणावीति दण्डायुधधरः परः तथायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति ये ब्रह्म विग्रहः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनाम् विग्रहाश्च ते नित्यम् तत्र सन्ति रक्षः कोणे शङ्खचक्र गदाम्बुजकराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहः सन्ति मध्यकूर्माधयो किलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्ति वायुकोणे परस्वक्षमालाभयवरान्वितः महारुद्रो वर्तते तः सरस्वत्यपि तादृशी ये ये तु रुद्रभेदास्युर्दक्षिणास्यादयो नृपा गौरी वेदाश्च ये सर्वे ते तत्र निवसन्ति चतुष्षष्ट्यागमा ये च ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्त्रश्च तत्रैव निवसन्ति अग्निकोणे रत्नकुम्भम् तदा मणिकरण्डकम् दधानो निजहस्ताभ्याम् कुबेरोदननायकः नानावीधी समायुक्तो महालक्ष्मी समन्वितः देव्यानिधिपतिस्त्वास्ते स्वगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यम् विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिता सदा ईशानकोणे विघ्नेशो नित्यम् पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य या सन्ति नृपोत्तमा ताः सर्वा निवसन्त्यत्र महेश्वर्यसमन्विताः प्रतिब्रह्माण्ड संस्थानाम् ब्रह्मादीनाम् समष्टयः एते ब्रह्मादयः प्रोक्ता सेवन्ते जगदीश्वरम् महामारक तस्याग्रे 100 योजनदैर्घ्यवान् प्रवासालोऽस्य परः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानाम् स्वामिन्यः 5 सन्ति च हृल्लेखा गगना रक्ता चतुर्धी तु कराळिका
महोच्चुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालदग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिप तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तडागाश्च सरांसि च श्रीदेव्या एव तारास्युस्ते तत्र निवसन्ति महाविद्या महाभेदा सन्ति तत्रैव भूमिप निजावरुणदेवीभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवता सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रं तु चिन्तामणिविनिर्मितम् सूर्योद्गारोपलैस्तद्वच्चन्द्रोद्गारोपलैस्तदा विद्युत्प्रभोपलैस्तम्भा कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्तं वस्तु किञ्चिन्न दृश्यते। व्यास उवाच तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तम्भ संयुक्ता चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाकान्त्या भ्राजन्ते मण्डपाशुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलका स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्स्रवा नृपा महापद्माटवी तद्वद्रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुरता हंसकारुण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितम् शृङ्गारमण्डपे देव्यो गायन्ति विविधैस्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षा विचिन्तनम् मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकै परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्म विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते मञ्चपुरा प्रोक्ता फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदर्धाङ्गो महेश्वरः कन्दर्पदर्शनासोद्यत् कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपरशून् वरं च निजबाहुभिः ददानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशः चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रः शीतलद्युतिः वामाङ्के सन्निषण्णास्या देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णा काञ्चीधाम विराजिता तप्त काञ्चन सन्नद्धवैधूर्याङ्गदभूषणा कनच्री चक्रताटङ्क विटनिकवदनाम्बुजा ललाटकान्ति विभवा विजितार्धसुधाकरा बिम्बकान्ति तिरस्कारी रदच्चद विराजिता लसत्कुङ्कुम कस्तूरी तिलकोद्भासितानना दिव्यचूडामणिस्पारच्चञ्चन्द्रक सूर्यका उद्यत्यभिसमस्वच्च नासाभरणभासुरा चिन्ताकलम्बितस्वच्च मुक्ता दुच्च विराजिता पाटीरपङ्ककर्पूर कुङ्कुमालङ्कृतस्तनी विचित्र विविधा कल्पा कम्बुसङ्काशकन्धरा दाडिमीफलबीजाभा दन्तपङ्क्ति विराजिता अनघ्यरत्नघटित मुकुटाञ्चितमस्तका मत्तालिमाला विलसद्लकाड्यमुखाम्भुजा
కళంకకార్ష నిర్ముక్త శరశ్చంద్ర నిభానన జాహ్నవీ సలిలావర్త శోభినాభి విభూషిత మాణిక్య శకలా భద్ర ముద్రికాంగుళి భూషిత పుండరీకదళాకార నయనత్రయ సుందరీ కల్పితాశ్చ మహారాగా పద్మరాగోజ్వల ప్రభా రత్నకింకిణికాయుక్త రత్నకంకణ శోభిత మణిముక్తా సరాపార లసత్పలక సంతతిః రత్నాంగుళి ప్రవితత ప్రభాజాలల సత్కరా కంచుకీ గుంపితాపార నానా రత్నతతి ద్యుతిః మల్లికా మోదితం మిల్లా మల్లికాలి సరావృత సువృత్త నిబిడోత్తుంగ కుచభారాలసా శివ వరపాశాంకుశాభీతి లసద్బాహు చతుష్టయ సర్వశృంగార వేషాఢ్య సుకుమారాంగవల్లరీ సౌందర్యధారా సర్వస్వ నిర్వ్యాజ కరుణామయీ నిజ సంలాప మాధుర్య వినిర్భర్సిత కశ్చపి కోటి కోటిరవిందూనాం కాంతిం యా బిభ్రతి పరా నానా సఖీభిః దాసీభిః తదా దేవాంగనాదిభిః సర్వాభిః దేవతాభిస్తు సమంతాత్ పరివేష్టితా ఇచ్ఛాశక్త్యా జ్ఞానశక్త్యా క్రియాశక్త్యా సమన్విత లజ్జా తుష్టిః తదా పుష్టిః కీర్తిః కాంతిః క్షమాదయా బుద్ధిర్మేధా స్మృతిర్లక్ష్మీర్మూర్తిమత్యోంగనా స్మృతాః జయా చ విజయా చైవాప్యజితా చాపరాజితా నిత్యా విలాసినీ దోర్ఘ్రీత్వఘోరా మంగళానవ పీఠశక్తయ ఏతాస్తు సేవంతేయాం పరాంబికాం యస్యాస్తు పార్శ్వభాగేస్తు నిధీతౌ శంఖపద్మకౌ నవరత్నవః నద్యః తథా వై కాంచనస్రవాః సప్తధాతువః నద్యో నిధిభ్యాంతు వినిర్గతాః సుధా సింధుందగామిన్యస్తాః సర్వాన్ నృపసత్తమా సా దేవీ భువనేశాని త్వద్వామాంకే విరాజతే సర్వే సత్వం మహేశస్య యత్సంఘాదేవ నాన్యథా చింతామణి గృహస్యాస్య ప్రమాణం శృణు భూమిప సహస్రయోజనాయాం మహాంతస్తత్ర చక్షతే తదుత్తరే మహాశాలాత్ పూర్వస్మాద్ ద్విగుణ